यनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिये नमः। श्रौत्रारन्ते च नेर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्। गतकक्षायाम् अस्माभिः भाषायां घञ् कृसृ गमि जनि नमिभ्यः इति वार्तिकपर्यन्तम् अधीतमासीत्। अत्र कक्षायां सा सहि वावहि चाचले पापतीनाम् उपसंख्यानम् इति वार्तिकात् पठामः। सा सहिश्च वावहिश्च चाचलिश्च पापतिश्च पापतयः तेषां पापतीनाम् इति एतदन्तेभ्यः अपि किकिनौ भवतः इति वक्तव्यम् इति अस्य वार्तिकस्य अर्थः। यङन्तेभ्यः सा सहि वावहि चाचलि पापति इति एतेभ्यः किकिनौ भवतः। पतेः नीगगा अभावश्च निपात्यते इति। इदानीं किं जातं, सहेः यङि द्वित्वादौ दीर्घोकितः इति दीर्घे किकिनौ प्रत्ययौ भवतः। तदानीं सासह्य इति जाते यस्य हलः इति सासह्य इत्यस्मात् की प्रत्ययः। इदानीं यस्य हलः इति यकारलोपे अतोलोपः इत्यनेन अकारलोपे सासः इ सासहि। एवमेव वावहि चाचलि पापति इति निर्देशः वार्तिके दृश्यते। तत्र वृत्ते विसर्गे सासहिः वावहिः चाचलिः पापतिः इति एवं रूपाणि सिद्ध्यन्ति। अग्रे अत्र नीगभावः नीग्वञ्चु इति प्राप्तस्य अभावः उच्यते इति। यङन्तेभ्यः सहत्यादिभ्यः किकिनौ स्तः पतेः नीगभावश्च निपात्यते पापतिः इति। पापतिः तत्र नीग्वञ्चु स्रंसु इत्यनेन नीग आगमः प्राप्तः, तदभावः निपात्यते। अग्रे स्वपितृशोर् नजिङ् स्वपितृशोः नजिङ् इति पदच्छेदः द्विपदम् इदं सूत्रम्। स्वपितृशोः इति पञ्चम्यर्थे षष्ठी विभक्ति द्विवचनं, नजिङ् इति प्रथमा विभक्ति एकवचनं विधीयमानम्। अनेन सूत्रेण नजिङ् आगमः विधीयते। स्वपिश्च त्रच्च स्वपितृशो तयोः स्वपितृशोः इति। स्वप् इति धातोः त्रष् इति धातोः नजिङ् नज् स्वप् नक् स्वप्नक् नाम स्वप् नज् स्वप्नज् चोह्कुः स्वप्नक् स्वप्नक् स्वप्नगौ स्वप्नक् स्वप्नग् स्वप्नजौ स्वप्नजः इति। एवमेव तृष्णक् त्रष् धातोः नजिङ् नज् इति अवशिष्यते, ष्टुत्वं तृष्णक् तृष्णजौ तृष्णजः इति। अग्रे दृशेश्च इति वाच्यम् इति काशिकादौ। काशिकाकारः कथयति स्वपितृशोर्नजिङ् इति स्वपितृशोर्धात्वरेव नजिङ् न, तत्र दृशधात्वरपि नजिङ् भवति इति वक्तव्यम् इति काशिकाकारः, वार्तिककारः न। तथा सति दृशधातोः नज् धृष्णक् इति भवति। अग्रे श्रवन्द्योरारुः श्रवन्द्योः आरुः इति पदच्छेदः द्विपदं सूत्रम्। श्रुवन्द्योः इति पञ्चम्यर्थे षष्ठी विभक्तिः। श्रुहिंसायां वदि अभिवादनस्तुत्योः इति द्वौ धातू विवक्षितौ। आभ्यां द्वाभ्यां धातुभ्याम् आरु प्रत्ययः स्यात् तच्छीलादिषु इत्यर्थः। एवञ्च श्रु धातोः आरु प्रत्यये सार्वधातुकार्धधातुकयोः इत्यनेन गुणे शर् आरु शरारु शरारुः। एवमेव वदि धातोः आरु प्रत्यये वदि इति इदित्तयम्, अतः इदितोनं धातोः इत्यनेन नुमागमः वन्द आरु वन्दारुः इति रूपं सिद्ध्यति। अग्रे भियः कृक्लुकनौ इति सूत्रम्। भियः भी
निभिभये इति धातोः पञ्चमी विभक्ते एकवचनं भियः कृक् लुकनौ इति प्रथमा विभक्ति द्विवचनं विधीयमानौ एतौ कृक् च लुकंश्च कृक्लुकनौ कृ क्लुकन् इति एतौ द्वौ प्रत्ययौ भवतः ताच्छीलादिषु अर्थेषु अत्र भी कृक् अनुबन्धलोपे भी रुक् इति अस्ति कृक् हलन्त्यं ककारस्य लोपः रु भी रु भीरुः कित्वात् सार्वधातुकार्धधातुकयोः इति प्राप्तः गुणः इति चैत्यनेन निषिध्यते भीरुः एवमेव भीलुकः क्लुकन् प्रत्यये उक इति अवशिष्यते भीलुकः इति रूपम् भीरुः भीलुकः कृकन्नपि वाच्यः इति सूत्रकारेण निभिभय इति धातोः कृ प्रत्ययः एवं क्लुकन् प्रत्ययः विहितः इदानीं कृकन् प्रत्ययोपि भवति इति वार्तिककारः आह अतः निभिभय इति धातोः कृकन् प्रत्ययानुबन्धलोपे रुक इति अवशिष्यते भी रुक भीरुकः इति अग्रे स्थेशभासपिसकसो वरच् इति सूत्रम् स्थेशभासपिसकसः वरच् इति पदच्छेदः द्विपदं सूत्रम् स्थेशभासपिसकसः पंचमी विभक्ति एकवचनं वरच् इति प्रथमा विभक्ति एकवचनं विधीयमानम् स्थाश्च ईशश्च भासश्च पिसश्च कश्च एतेषां समाहारद्वन्द्वः स्थेशभासपिसकः तस्मात् स्थेशभासपिसकसः ष्ठागतिनिवृत्तौ इति धातुः ईश ऐश्वर्ये इति धातुः भास्रदीप्तौ इति धातुः पिसृपेसृगतौ इति धातुः कसगतौ इति धातुः एतेभ्यः वरच्च स्यात् ताच्छीलादिषु अर्थेषु इति ष्ठागतिनिवृत्तौ इति धातोः वरच्च प्रत्यये स्थावर स्थावर सुबन्धप्रक्रियायां स्थावरः ईश धातोः वरच्च प्रत्यये ईश्वरः भास धातोः वरच्च प्रत्यये भास्वरः एवं पिस धातोः वरच्च प्रत्यये पिस्वर पुगन्त इत्यनेन गुणः पेस्वरः ततः कस् धातोः वरच्च प्रत्यये कस्वरः इति अग्रे सूत्रं यश्च यङः इति सूत्रम् यः च यङः इति पदच्छेदः त्रिपदं सूत्रम् या प्रापणे इति धातोः यः इति पंचमी विभक्ति एकवचने भवति च इति अव्ययम् यङः इत्यपि पंचमी विभक्ति एकवचनम् एवञ्च यातेः यङन्तात् वरच् स्यात् तच्छीलादिषु अर्थेषु या प्रापणे इति धातोः यङन्तात् वरच् प्रत्ययः भवति या धातोः इदानीं धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रेण यङ् प्रत्ययः भवति या यङ् संयमोः इत्यनेन द्वित्वं या यङ् पूर्वभ्यासः हलादिशेषः ह्रस्वः या य इति जातं य इति स्थिते इदानीं यश्च यङः यङन्तः वर्तते अत्र अतः वरच् प्रत्ययः य वर इति स्थिते अतो लोपः इत्यनेन लोपे ततः यस्य हलः इत्यनेन यकारस्य लोपे दीर्घोकितः इत्यनेन अभ्यासस्य दीर्घे या वरः इति अस्ति इदानीं या वर इति स्थिते अतो लोपः इत्यनेन लोपे अल्लोपस्य स्थानिवद्भावेन आतो लोपेट् च इत्यनेन आलोपे कर्तव्ये अचः परस्मिन् इति स्थानिवद्भावः न भवति नपदान्तद्रुवचन वरे वरे प्रत्यये परे स्थानिवद्भावः नास्ति इति पूर्वम् अधीतमस्माभिः तस्य अचः परस्मिन् इति स्थानिवद्भावे प्राप्ते पदस्य चरमावयवे दुर्वतनादौ च कर्तव्ये परनिमित्तो जादेशः न स्थानिवत् तस्य यलोपं प्रति स्थानिवद्भाव निषेधात् लोपोयोर्वलेति यलोपः या वर स्थानिवद्भावः न भवति अतः यलोपे कर्तव्ये स्थानिवद्भावः नास्ति यलोपः भवति लोपोयोर्वलि या वरः अल्लोपस्य स्थानिवत्वम् आश्रित्य आतो लोप इति प्राप्ते वरे लुप्तं न स्थानिवत् या वरः एतत् उक्तम् अग्रे भ्राज भास ध्रुवि द्युतोर्जि प्रूजुग्रावस्त्वः क्विप् इति सूत्रम्
भ्राजभास धुर्विद्युतोर्जि प्रूजुग्रावस्तुवः क्विप् इति पदच्छेदः। द्विपदं सूत्रं भ्राजभास धुर्विद्युतोर्जि प्रूजुग्रावस्तुवः इति पंचमी विभक्ति एकवचनं, क्विप् इति प्रथमा विभक्ति एकवचनं विधीयमानम्। भ्राजश्च भासश्च धुर्विश्च द्युतश्च ऊर्जिश्च पाच जुश्च ग्रावस्तुश्च एतेषां समाहारद्वन्द्वः भ्राजभास धुर्विद्युतोर्जि प्रूजुग्रावस्तु। तस्मात् भ्राजभास धुर्विद्युतोर्जि प्रूजुग्रावस्तुवः पुंस्त्वमार्षं यद्यपि स्तुनः इति प्राप्नोति समाहारद्वन्द्वे, समाहारद्वन्द्वः एव पुंस्त्वम् आर्षम्। अग्रे अत्र भ्राज भास धुर्वि द्युत ऊर्जि प्रू जु ग्रावस्तु इति अष्टौ धातवः सन्ति। विभ्राट् भ्राज भ्राजर्दीप्तौ इति धातोः वीति उपसर्गपूर्वक भ्राज क्विप्। इदानीं व्रश्च इत्यादिना षत्वं भ्राश ततः ष्टुत्वं भ्राट् विभ्राट् इति। अग्रे भासर्दीप्तौ इति धातोः भाः क्विप् क्विप् सर्वलोपि ज्ञायते। क्विप् पकारस्य अलन्त्यं ककारस्य लशपतद्धिते इकारस्य उपदेशे नास्केत् वकारस्य वेर्प्रत्ययस्य भाः भासो भासः। धूः धुर्वी इति धातुः तस्मात् क्विप् प्रत्ययः सर्वलोपे राल्लोपः इति वकारस्य लोपः धुर् इति जातम्। इदानीं रेपान् वोर् उपदाया दीर्घ इकः इत्यनेन उपदा दीर्घः धूः धुरौ इति। अग्रे द्युतद्वीप्तौ इति धातोः वीति उपसर्गपूर्वकः क्विप् प्रत्ययः विद्युत्। ऊर्ज धातोः क्विप् चोक्कुः इति कुत्वम् ऊर्क् ऊर्जौ ऊर्जः। प्रूपालनपूर्णयोः इति धातोः क्विप् उदोष्ठ्यपूर्वस्य इत्यनेन उत्वं रपरः रवोरुपदाया दीर्घ इकः इत्यनेन दीर्घः पूः पुरौ पुरः। दृशिग्रहणस्य अपकर्षात् जवतेर्दीर्घः। अन्येभ्योऽपि दृश्यते इति अग्रिमसूत्रं वर्तते। ततः दृश्यते इति दृशिग्रहणम् अपकर्ष्यते, अपकर्षणात् जवतेः दीर्घः भवति। अत्र एवं स्वीकारे व्याख्यानमेव शरणम्। अतः जु क्विप् जूः जुवौ जुवः। ग्रावशब्दस्य धातुना समासः ग्रावस्तु ग्रावं स्तौति इति ग्रावस्तु इति ग्रावशब्दस्य स्तु इति धातुना समासः सूत्रे निपात्यते। भ्राजभास इति सूत्रे निपात्यते। ततः क्विप् ग्रावस्तु क्विप् क्विप् सर्वलोपि ह्रस्वसप्तिकृति तुक् इत्यनेन धातोः तुगागमः ग्रावस्तुत् इति। अग्रे सूत्रम् अन्येभ्योऽपि दृश्यते इति। अन्येभ्यः अपि धातुभ्यः किं क्विप् प्रत्ययः दृश्यते। भ्राजभास इत्यादि सूत्रोपात्तापेक्षया अन्येभ्योऽपि धातुभ्यः तच्छीलादिषु कर्तृषु क्विप् दृश्यते इति। क्विप् छित् तेन छित् भित् भिदिर्विदारण छिदिर् द्वैदीभावि छिद् क्विप् क्विप् सर्वलोपि छित् चिद् खरिच चर्तुं चित् चिद् चिदौ चिदः। एवं भित् भिद् भिदौ भिदः। दृशिग्रहणं विध्यन्तरूप संग्रहार्थम् अन्येभ्योऽपि दृश्यते इत्यत्र दृश्यग्रहणमस्ति खलु। दृशिग्रहणं विध्यन्तरूप उपसंग्रहार्थं नाम विधीयते इति विधिः कार्यमुच्यते। कार्यान्तरोपसंग्रहार्थं दृशिग्रहणं कृतं वर्तते। तेन क्वचित् दीर्घः भवति, क्वचित् संप्रसारणं भवति, क्वचित् द्वित्वं भवति, क्वचित् ह्रस्वः भवति। अतः एतत् सर्वं संग्रह्य वार्तिकं प्रणीतं वर्तते वार्तिकाचार्यैः। क्विप् वचि प्रच्चायतस्तु कटप्रोजुश्रीणां दीर्घो असंप्रसारणञ्च इति। क्विप् वचि इत्यादिना उणादिसूत्रेण केषाञ्चित् सिद्धे तच्छीलादौ तृणाबाधामाभूत् इति वार्तिके ग्रहणम्। क्विप् वचि प्रच्चाय इति एकम् उणादिसूत्रमस्ति। तेन उणादिसूत्रेणापि क्वचित् धातुभ्यः क्विप् प्रत्ययः विहितः, अनेनापि क्विप् विधीयते।
किंतु उणादिसूत्रेण यः क्विप् प्रत्ययः विहितः सः तु तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु नास्ति। अतः तत् तच्छील तद्धर्माद्यर्थेषु त्रन् इति सूत्रेण त्रन् प्रत्ययः प्राप्तः। तत्र त्रन् प्रत्ययः मा भवतु इत्येतदर्थम् एतेभ्यः धातुभ्यः क्विप् एव भवतु इत्येतदर्थम् एतद्वार्तिकम् अत्र पुनः उपात्तम्। अतः अनेन वार्तिकेन यः क्विप् प्रत्ययः विधीयते सः तु त्रिषु अर्थेषु भवति। उणादिसूत्रेषु सः अर्थः नास्ति, तच्छील तद्धर्माद्यर्थः नास्ति। क्विब्वचि इत्यादिना उणादिसूत्रेण केषाञ्चित् सिद्धे, केषाञ्चित् अग्रे केषाञ्चित् उदाहरणानां सिद्धे तच्छीलादौ त्रनाबाधा माभूत् इति वार्तिके ग्रहणं। वक्ति इति वाक् क्विब् वचि वच वच परिभाषणे इति धातोः इदानीं वच क्विप् क्विप् सर्वलोपी। क्वचित् दीर्घः इति उक्तं, दृशिग्रहणात् क्वचित् दीर्घः वाच् इति जातं। वाच् चोक्कुः वाक् वाग् वाचो वाचः वाचं वाचो वाचः क्विप् वचि इति। आयतं स्तौ किं वक्ति इति वाक्, पृच्छति इति प्राट्, क्विप् वचि पृच्छि पृच्छति इति प्राट्। अत्रापि पृच्छ धातोः क्विप् सर्वलोपी वृश्च इत्यनेन वृश्च भ्रश्च स्रज म्रज जराज ब्राज छशां शः छशान्तयोः इति उक्तं, छान्तः वर्तते अतः शः प्रश् इति जातम्। उपदादीर्घः प्राश् जष्ट्वं प्राट् प्राड् इति। आयतं स्तौति इति आयतस्तुः। आयत इति उपपदे ष्टुय् स्तुतौ इति धातुः क्विप् तस्यैव दीर्घः आयतस्तुः। क्वचित् दीर्घः क्वचित् सम्प्रसारणं क्वचित् द्वे क्वचित् ह्रस्वः। कटं प्रवते इति कटप्रूः। जूः उक्तः तद् क्वचित् किमुक्तं जूः इत्यत्र क्वचित् दीर्घः जूः सौत्रो धातुः। श्रयति हरिम् इति श्रीः श्रीसेवायां श्री क्विप् क्वचित् दीर्घः श्रीः। अग्रे द्युतिगमि जुहोतीनां द्वे च द्युतदीप्तौ गमलृगतौ हू दानादनयोः इति एतेभ्यः द्वित्वं भवति क्विप् अपि भवति इति वक्तव्यम् इति वार्तिकम् आरब्धम्। दृशिग्रहणात् अभ्याससंज्ञा दिद्युत् द्युतदीप्तौ क्विप् दृशिग्रहणात् द्वित्वं क्वचित् द्वे इति उक्तं पूर्वं। क्वचित् दीर्घः क्वचित् सम्प्रसारणं क्वचित् द्वे क्वचित् ह्रस्वः, अतः अत्र क्वचित् द्वित्वं। द्युत् द्युत् क्विप् सर्वलोपी द्युत् द्युत् दु द्युत् इत्यत्र सम्प्रसारणं भवति। द्युत् यकारस्य सम्प्रसारणम् इकारः पूर्वभ्यासः अलादिशेषः दि द्युत् दिद्युत् इति। गम धातोः गम गम क्विप् गम क्विप् धातोः द्वित्वं गम गम क्विप् क्विप् सर्वलोपी गम गम ग गम जगम जगम। इदानीं जगम इति स्थिते गमे गमे गमः कौ इति एकं सूत्रमस्ति, तेन मकारस्य लोपः भवति। ज गम मकारस्य लोपः जग। अयं क्विप् खलु कित्, अतः ह्रस्वस्य पिति कृते तु कित्यनेन तुगागमः जगत् जगत् जगति जगन्ति इति। तदनन्तरं जुहोतेः हू दानादनयोः हू क्विप् द्वित्वं हू हू क्विप् कुहोश्चुः झूः क्विप् क्विप् सर्वलोपी। इदानीम् अभ्यासे चर्चा। जू हू इदानीं जुहोतेर्दीर्घश्च इत्यनेन क्विप् प्रत्यये परे अभ्यासात् परे विद्यमानस्य हू इत्यस्य दीर्घः जुहू इति जातम्। सु ऋत्वे विसर्गे जुहूः इति। अग्रे जुहूः अनन्तरं जुहूः अनन्तरं किमस्ति दृ भये इति धातुः अस्य ह्रस्वश्च दृ दीर्यति इति ददृत् दृ क्विप् द्वित्वं दृ दृ क्विप् सर्वलोपी दृ दृ पूर्वभ्यासः उरत्
हलादिशेषः अभ्यासे चर्चा सर्वं जातं द इति जातं द दृ तु इति अस्ति अत्र क्विप् प्रत्ययपरे दृ इति दीर्घस्य ह्रस्वः विधीयते ददृ क्विप् ह्रस्वस्य प्रतिकृतितो इत्यनेन तुगागमः ददृत् इति अग्रे ध्यायते सम्प्रसारणं च इति वार्तिकम् ध्यै चिन्तायाम् इति धातुः वर्तते अस्मात् क्विप् प्रत्ययः भवति धातोः सम्प्रसारणमपि भवति ध्यै क्विप् आदे च उपदेशे शिति उपदेशे यजन्तस्य धातुः आत्वं स्यात् न तु शिति ध्या क्विप् क्विप् सर्वलोपि सम्प्रसारणं यकारस्य इकारः धु इ आ सम्प्रसारणाच्च इति पूर्वरूपं हलः हल उत्तरस्य सम्प्रसारणस्य इको दीर्घः स्यात् धी सु ऋत्वे विसर्गे धीः इति एका प्रक्रिया एवमपि केचन कथयन्ति ध्यै इत्यवस्थायामेव क्विप् ततः यकारस्य सम्प्रसारणं धु इ ऐ सम्प्रसारणाच्च पूर्वरूपं धी हलः दीर्घः धी धीः धियो धियः अग्रे सूत्रं भुवः संज्ञान्तरयोः इति भुवः संज्ञान्तरयोः भ्राजभासधुरिद्युतोर्जिप्रुजुग्रावस्तुः क्विप् इति सूत्रात् क्विप् इति अनुवर्तते भुवः इति भू इति धातोः पञ्चमी विभक्ते एकवचनं संज्ञान्तरयोः संज्ञा च अन्तरश्च संज्ञान्तरौ तयोः संज्ञान्तरयोः संज्ञायाम् अन्तरे च गम्यमाने भूधातोः क्विप् प्रत्ययः भवति संज्ञान्तरयोः एव इति नियमार्थम् इदं सूत्रम् संज्ञायामः मित्रभूः नाम कश्चित् तत्र संज्ञा अस्ति अतः संज्ञायां विग्रहवाक्यादिकं न प्रदर्श्यते मित्रभूः स्वपदविग्रहः नास्ति मित्राणि मित्राणि भवन्ति अथवा मित्रं भवति इति मित्रभूः संज्ञा मित्रभूः नाम कश्चित् धनिक अधमर्णयोः अन्तरे यः तिष्ठति विश्वासार्थं सः प्रतिभूः इति अन्तरे नाम मध्ये धनिक अधमर्णयोः बैंक वित्तकोशः धनिकः अधमर्णः बैंक तः यः लोन् स्वीकरोति बैंक जनाः स्वयं लोन् न यच्छन्ति मध्यवर्ती कश्चित् अपेक्षितः अतः विश्वासार्थं तं मध्ये संस्थाप्य बैंक वित्तकोशः अधमर्णाय धनं ददाति अतः मध्ये यः तिष्ठति धनिक अधमर्णयोः मध्ये अन्तरे यः तिष्ठति विश्वासार्थं सः प्रतिभूः इति उच्यते प्रति इति उपसर्गपूर्वक भू इत्यस्मात् क्विप् प्रतिभूः अग्रे विप्रसंभ्योड्वसंज्ञायाम् इति विप्रसंभ्यः डु असंज्ञायाम् इति पदच्छेदः त्रिपदं सूत्रं विप्रसंभ्यः विप्रसंभ्यः पंचमी विभक्ति बहुवचनं डु इति लुप्ता प्रथमा विभक्ति एकवचनं विधीयमानम् असंज्ञायाम् इति सप्तमी विभक्ति एकवचनं विश्च प्रश्च संश्च विप्रसंमः तेभ्यः विप्रसंभ्यः एभ्यः परे विद्यमानेभ्यः भू भुवः संज्ञान्तरयोः इति सूत्रात् भुवः इति अनुवर्तते भुवः डुः स्यात् असंज्ञायाम् पूर्वं संज्ञायाम् अन्तरे च प्राप्ते इदानीम् असंज्ञार्थम् इदं वचनम् एभ्यः भुवः डुः स्यात् न तु संज्ञायाम् विभुः व्यापकः विभवति इदानीं तच्छील तद्धर्म इति समाप्तं वर्तते ध्यायते सम्प्रसारणं च इति वार्तिकपर्यन्तमेव तस्य सम्भवः नाम भुवः संज्ञान्तरयोः इति पर्यन्तमपि क्विप् इति अनुवर्तते आक्वेस्तच्छील इति सूत्रस्य अधिकारः तावत्पर्यन्तमस्ति इतः परं तु नास्ति भवतु वि इति उपसर्गपूर्वक भूधातोः डु प्रत्ययः डु चुटु अयं डित् डु इत्यस्य सः डित् डित्वात् अभस्यापि टेः लोपः भवति भू इति ऊकारस्य लोपः विभु विभु विभुः प्र इति उपसर्गपूर्वक भूधातोः डु प्रत्ययः प्रभुः स्वामी समिति उपसर्गपूर्वक भूधातोः क्विप् प्रत्ययः संभुः जनिता संज्ञायां तु विभुर्नाम कश्चित् इत्येव भुवः संज्ञान्तरयोः इत्यनेन तत्र क्विप् प्रत्ययः एव
मितद्रुआदिभ्य उपसंख्यानम् इति एकं वार्तिकं। मितद्रु आदि सिद्ध्यर्थं डु प्रत्ययः अत्र वक्तव्यः इति अस्य वार्तिकस्य अर्थः वर्तते। मितं द्रवति इति विग्रहे मितद्रु इत्यस्मात् क्विप् प्रत्ययः मितद्रुः। एवमेव मितद्रुः, समुद्रुः, शतद्रुः, शम्भुः, शम्भवति इति शम्भुः। अन्तर्भावितण्यर्थः अत्र भवति शम्भुः इत्यत्र शम्भावयति इति विग्रहः कर्तव्यः। शम्भवति न शम्भावयति इति शम्भुः भूधातोरेव, किन्तु अत्र निजर्थः निज प्रेरणार्थे वर्तते, सः अर्थः अत्र वक्तव्यः। अग्रे धः कर्मणि ष्ट्रन्, धः कर्मणि ष्ट्रन् इति पदच्छेदः त्रिपदं सूत्रम्। धः इत्यनेन धेट् पाने इति धातुः डुधाय धारणपोषणयोः इति धातुद्वयं गृह्यते। धः इति पंचमी विभक्ति एकवचनं। धेटः धान्यश्च कर्मणि अर्थे ष्ट्रन् स्यात्। ष्ट्रन् इत्यत्र शकारस्य शफ् प्रत्ययस्य इत्यनेन इत्संज्ञा। यद्यपि अयं त्रन् षृत्रन् षकारं निमित्तीकृत्य अत्र ष्टुत्वम् आगतमासीत्, शकारः इदानीं गतः इति कृत्वा तन्निमित्तीकृत्य आगतं ष्टुत्वमपि निवर्तते। निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायेन। लोपे किं जातं त्रन् अनुबन्धलोपे त्र इति अवशिष्यते। इदानीं धात्र धात्र ष्ट्रन् षित् खलु, अतः षद्गौरादिभ्यश्च इति सूत्रेण ङीष् प्रत्यये बसंज्ञायां विस्यति च इति कारलोपे स्वबन्धप्रक्रियायां धात्री। जनन्याम् अलकी वसुमत्युपमातृषु धात्री धात्री इति धात्री जनन्यां जनन्यामलकी जननी आमलकी वसुमती उपमातृषु धात्री इति वर्तते इति कोशवाक्यमिति मन्ये। अग्रे दाम्ने शसयुजस्तुतुतस्सिचमिहापतादशनः करणे इति सूत्रम्। दाम्ने शसयुजस्तुतुतस्सिचमिहापतादशनः करणे इति पदच्छेदः द्विपदं सूत्रम्। दाम्ने शसयुजस्तुतुतस्सिचमिहापतादशनः इति पंचमी विभक्ति एकवचनं, करणे इति सप्तमी विभक्ति एकवचनं। दाप् च नेश्च शसश्च युश्च युजश्च स्तुश्च तुदश्च सिश्च सिचश्च मिहश्च पतश्च दशश्च नहश्च इति त्रयोदश सन्ति। एतेषां त्रयोदशानां द्वन्द्वः समाहारद्वन्द्वः। दाम्ने शसयुजस्तुतुतस्सिचमिहापतादश नथ् नहोधः तस्मात् दाम्ने शसयुजस्तुतुतस्सिचमिहापतादशनः करणे। दाप् धः कर्मणि ष्ट्रन् इति सूत्रात् ष्ट्रन् इति अनुवर्तते। दाबादेः दाम्ने इत्यादीनां ष्ट्रन् प्रत्ययः स्यात् करणे अर्थे इति अर्थः। दान्ति अनेन इति दात्रम्। दाप् लवने इति धातु, दाप् लवने इति धातुः दान्ति अनेन इति दात्रम्। दाप् हलन्त्यं दात्र दात्रम्। एवमेव नि नीयते अनेन इति नेत्रम्। नी धातोः ष्ट्रन् सार्वधातुक इति गुणः नेत्रम्। अग्रे शसु शसु धातोः ष्ट्रन् प्रत्ययः दाम्ने इत्यादिना शस् त्र इति अस्ति। इदानीम् अत्र आर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः प्राप्तः। इडागमे प्राप्ते तन्निषेधाय आह तितुत्र तत शिशुसर कसेषु च इति। तितुत्र तत शिशुसर कसेषु च इति पदच्छेदः द्विपदं सूत्रम्। तितुत्र तत शिशुसर कसेषु इति सप्तमी विभक्ति बहुवचनं च इति अव्ययम्। तिश्च तुश्च त्रश्च तश्च थश्च सिश्च सुश्च रश्च कश्च सश्च इति
दश प्रत्ययाः अत्र सन्ति। तितुत्र तथा शिशुसरा कसाः तेषु कसेषु। येषां दशानां कृत्प्रत्ययानाम् इण् न स्यात्। अर्धधातुकस्य गोलादेः इति सूत्रात् इति अनुवर्तते। अत्र अत्र इति अस्ति खलु, शस्त्र इति अर्धधातुकस्य गोलादेः इत्यनेन इडागमे प्राप्ते तितुत्र तथा सुसुसरा कसेषु च इत्यनेन इडागमः निषिध्यते। निषेधे शस्त्रम् इति। अग्रे योत्रं यु मिश्रणामिश्रणयोः अनिट्टयम् अदादिगणे पठितः। यु त्र सार्वधातुकस्य गुणः योत्रम्। एवं युज् धातोः युज् ष्ट्रन् युज् त्र पुगन्त इत्यनेन गुणः योज् त्र चोः कुः इति कुत्वं योक्त्रम्। एवं स्तोत्रं स्तौति अनेन इति स्तोत्रम्। एवं तुदति अनेन तोत्रम्। एवं से सि अत्र कथं रूपं सेत्रं सि धातोः शीबन्धने सिनोति इति सेत्रं। शिचिर्क्षरणे सेकत्रं। मिह बन्धने मिह त्र पुगन्त इति गुणः मेह त्र होढः मेढ त्र जशस्ततोर्दोदः मेढ ध्र डोडे ष्टुत्वं मेढ ढ्र डोडे लोपः मेढ्र मेढ्र मेढ्रम्। एवं पत्रं पतन्द्रपतने पत् त्र पत्रं पत्रम्। एवं दंशदशने दंष्ट्रा इति। एतद् दंष्ट्रा इति क्वचित् षित्कार्यं न भवति इति अजादिगणे दंष्ट्रा इति पठ्यते। अग्रे नध्री नः प्रह्वत्वे शब्दे च नः ष्ट्रन् नः त्र नहोद्धः नद् त्र जशस्ततोर्दोदः नध्र। इदानीं षित्वात् षिद्गोरादिभ्यश्चङेष नध्री दंष्ट्रा इति तत्र स्त्रीप्रत्ययप्रकरणे उक्तं। ष्ट्रनः षित्वम् अनित्यमिति अनित्यत्वात् क्वचित् डापेव भवति दंष्ट्रा इति। अग्रे हलसूकरयोः अत्र तितुत्र इत्यत्र उदाहरणं ति इत्यस्य तन्तिः इति। तु इत्यस्य सक्तुः त्र इत्यस्य दृष्टं त इत्यस्य त्र इत्यत्र शस्त्रं पत्रम् इत्यादि त इत्यस्य हस्तः थ इत्यस्य कुष्ठं सि इत्यस्य कुक्षिः सु इत्यस्य इक्षुः। अग्रे सर इत्यस्य सरः अक्षरम् अशेः सरन् प्रत्ययः क इत्यत्र शल्कः शलेः कः इति स इति वत्सः इति। एवम् उदाहरणानि अधः व्याख्याने दत्तानि सन्ति। भवतु अस्माकं कृते त्र इति अपेक्षितं तदुक्तम्। अग्रे हलसूकरयोः पुवः हलसूकरयोः पुवः इति पदच्छेदः। हलसूकरयोः इति सप्तमी विभक्ति एकवचनं द्विवचनं पुवः इति पंचमी विभक्ति एकवचनं। धः कर्मणि ष्ट्रन् इति सूत्रात् ष्ट्रन् इति अनुवर्तते। अत्र पुवः इत्यनेन पुङ्पवने पुञ्पवने इति धातुद्वयमपि गृह्यते। अतः पुङ्पूञोः करणे ष्ट्रन् स्यात्। तच्चेत् करणं हलसूकरयोः अवयवः। तत्करणं हलसूकरयोः अवयवश्चेत् हलसूकरयोः इति मया किञ्चित् अन्यथा व्याख्यातं। हलसूकरयोः उपपदयोः इति न, हलसूकरयोः इति अवयवषष्ठी। पुङ्पूञोः करणे ष्ट्रन् स्यात् तच्चेत् करणं हलसूकरयोः अवयवः। हलस्य सूकरस्य वा पोत्रं पू ष्ट्रन् पूत्र पोत्र पोत्रं हलस्य सूकरस्य वा पोत्रं। हलः नाम ज्ञायते, कृषिक्षेत्रे उपयुज्यते। सूकरः नाम प्राणिविशेषः, मुखमित्यर्थः। अर्तिलूधूसूखनसहचर इत्रः। अर्तिलूधूसूखनसहचरः पंचमी विभक्ति एकवचनम् इत्रः इति प्रथमा विभक्ति एकवचनं विधीयमानम्।
इत्र इति प्रत्ययः अनेन सूत्रेण विधीयते अर्तिश्च लूश्च धूश्च सूश्च खनश्च सहश्च चर्च इति सप्तधातवः सन्ति एतेषां समाहारद्वन्द्वः अर्तिलूधूसूखनसः चः तस्मात् चरः ऋगतौ इत्र सार्वधातुकति गुणः अर् इत्र अरित्र अरित्रम् एवं लु इत्र सार्वधातुक अर्धधातुकयोः गुणः यतोहि इत्र इति अयं प्रत्ययः अर्धधातुकः लो इत्र इचोयवायवः लव इत्र लवित्रम् एवं धूयि कंपने धू इत्र सार्वधातुकति गुणः धो इत्र यचोयवायवः धवित्र धवित्रम् अग्रे सवित्रं शूय् धातोः इत्र सार्वधातुकति गुणः सो इत्र सवित्र सवित्रम् एवं खनित्रं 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 खन इत्र खनित्रम् एवं सहित्रं चरित्रम् अग्रे पुवस्संज्ञायां पुञ् पवने इति धातोः संज्ञायां गम्यमानायाम् इत्र प्रत्ययः भवति पवित्रं पुवस्संज्ञायां करणे एव पवित्रं पूयते अनेन आज्यम् इति विग्रहः पवित्रम् येन आज्यम् उत्पूयते यच्च अनामिका वेष्टनं पूयते आचमनोदकादिकम् अनेन पूयते आचमनोदकादिकम् अनेन इति विग्रहं मत्वा उच्यते अनामिकवेष्टनम् इति येन आज्यम् उत्पूयते यच्च अनामिकवेष्टनम् इति भवतु पूय् धातोः संज्ञायाम् इत्र प्रत्ययः भवति पवित्रम् पवित्रम् इति अत्र धरन्ति येन आज्यम् उत्पूयते यच्च अनामिका वेष्टनम् अत्र धरन्ति तस्य पवित्रमिति संज्ञा भवतु कर्तरि चर्षि देवतयोः कर्तरि च ऋषि देवतयोः इति पदच्छेदः त्रिपदं सूत्रम् पुवस्संज्ञायाम् इति सूत्रात् पुवः इति अनुवर्तते पञ्चम्यन्तं पदम् पुवः एवं पूर्वसूत्रात् अर्तिलूदु सूकनसाचर इत्रः इति सूत्रात् इत्रः इति अनुवर्तते एवञ्च कर्तरि चर्षि देवतयोः इति सूत्रस्य अर्थः पुवः इत्रः स्यात् ऋषौ करणे देवतायां कर्तरि इति पुवः इत्रः स्यात् ऋषौ करणे देवतायां कर्तरि यथा संख्यमन्वयः ऋषौ करणे अर्थे करणे इत्यपि अनुवर्तते देवतायां कर्तरि ऋषिः वेदमन्त्रः अत्र ऋषिः इत्युक्ते वसिष्ठः एवं न ऋषिः वेदमन्त्रः तदुक्तं ऋषिणा इत्यत्र तथा दर्शनात् तदुक्तं ऋषिणा इति वाक्ये तदुक्तं वेदेन इति अर्थः पूयते अनेन इति पवित्रम् पूयते अनेन इति पवित्रम् देवतायां तु अग्निः पवित्रं समापुनातु इति ऋषौ नाम वेदे एवं देवतायां पूय् धातोः वेदे करणे देवतायां कर्तरि इत्र प्रत्ययः भवति पूयते अनेन करणे पवित्रं ऋषिः वेदः वेदः पवित्रं देवतायां तु अग्निः पवित्रं देवता अग्निः पवित्रम् अग्निः पवते अथवा पुनाति अग्निः पवित्रं कर्तरि वर्तते अग्निः पवित्रं पश्यतु पूयते अनेन करणे वर्तते ऋषौ पवित्रम् इति एवञ्च इदानीं कर्तरि चर्षि देवतयोः इति सूत्रेण इदं पूर्वकृदन्तप्रकरणम् अत्र समाप्यते श्रोत्रारन्ति च निर्गुण्यैर्महर्षिभिः दिवं तुष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्